श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीकृष्णभुजङ्गप्रयाताष्टकं सदा गोपिकामण्डले राजमानं लसन्नृत्यबन्धादिलीलानिदानं गलद्दर्पकन्दर्पशोभाभिधानं भजे नन्दसूनुं सदानन्दरूपं व्रजश्रीजनानन्दसन्दोहसक्तं सुधावर्षिवंशीनिनादानुरक्तं त्रिभङ्गाकृति स्वीकृत स्वीयभक्तं भजे नन्दसूनुं सदानन्दरूपं सुरद्रासलीला विलासातिरम्यं परित्यक्तगेहादिदासैकगम्यं विमानस्थिताशेषदेवादिनम्यं भजे नन्दसूनुं सदानन्दरूपं स्वलीलारसानन्ददुग्धोदमग्रं प्रियस्वामिनी बाहुकण्ठैकलग्रं रसात्मैकरूपावबोधं त्रिभङ्गं भजे नन्दसूनुं सदानन्दरूपं रसामोदसम्पादकं मन्दहासं कृताबीरनारीविहारैकरासं प्रकाशीकृतस्वीयनानाविलासं भजे नन्दसूनुं सदानन्दरूपं जितानङ्गसर्वाङ्गशोभाभिरामं क्षपापूरितस्वामिनि वृन्दकामं निजादीनतावर्ति रामातिवामं भजे नन्दसूनुं सदानन्दरूपं सुसङ्गीकृतानन्तगोपालबालं वृतस्वीयगोपीमनोवृत्तिपालं कृतानन्दचौर्यादिलीलारसालं भजे नन्दसूनुं सदानन्दरूपं धृताद्रीश गोवर्धनदारहस्तं परित्रात गोगोपगोपीसमस्तं सुराधीश सर्वादिदेवप्रशस्तं भजे नन्दसूनुं सदानन्दरूपम् इति श्रीकृष्णभुजङ्गप्रयाताष्टकं समाप्तम्।